नमस्कारः सुप्रभातं मित्राणि। तो सम्प्रति वयं काण्ट्राक्ट् टीचर् 2021 निमित्तं प्रातःकाले अस्माकं द्वितीयपत्रं संस्कृतशिक्षणं पुनश्च सायंकाले सामान्यपत्रं पठामः। तर्हि इदानीं प्रातःकाले वयम् अद्य संस्कृतशिक्षणस्य उद्देश्यानां सन्दर्भे आलोचनां कुर्मः। विगतदिने वयं संस्कृतशिक्षणस्य महत्त्वं किम् अस्ति विषयेऽस्मिन् चर्चां कृतवन्तः आसन्। अद्य वयं शिक्षण उद्देश्यानां सन्दर्भे एव आलोचनां कुर्मः। अत्र ये त्रयः पक्षाः सन्ति, ज्ञानात्मकपक्षः, पुनश्च भावात्मकपक्षः, पुनश्च मनोगत्यात्मकपक्षः। एतेषु त्रिषु विषयेषु अपि चर्चां वयम् अत्र कुर्मः। तर्हि प्रारम्भं कुर्मः एव। अद्य जानीमः के विषयाः सन्ति। शिक्षादानपद्धत्यां मुख्यतः त्रयः उपभागाः सन्ति, यथा संस्कृतशिक्षणस्य सामान्यं महत्त्वं तथा उद्देश्यं, पुनश्च माध्यमिकस्तरे संस्कृतशिक्षायाः महत्त्वं, संस्कृतशिक्षायाः सुगमकौशलं यत्र श्रवणं, वाचनं, पठनं, लेखनम् एते विषयाः सन्ति। एतस्मिन् सन्दर्भे वयम् अस्माकं पूर्वमेव संस्कृतशिक्षणस्य महत्त्वं विषये चर्चां कृतवन्तः आसन्। भवन्तः यदि तद् न दृष्टवन्तः ऐ बटन् मध्ये अस्ति, गत्वा तद् द्रष्टुम् अर्हन्ति। इदानीं वयं संस्कृतशिक्षणस्य उद्देश्यं किम् अस्ति, संस्कृतशिक्षणम् अर्थात् अस्माकं शिक्षणस्य किम् उद्देश्यम् अस्ति तस्मिन् विषये जानीमः। अस्माकं शिक्षणस्य उद्देश्यं भवति व्यावहारिककौशलप्राप्ति। शिक्षणस्य उद्देश्यं भवति व्यावहारिककौशलप्राप्ति, पुनश्च प्रभाव उत्पादकता। अस्माकं लक्ष्यमस्ति छात्राः कथं स्वस्य व्यवहारेषु कुशलतां प्राप्स्यन्ति, कथं स्वस्य व्यवहारे स्थिरभावं प्रदर्शयिष्यन्ति, पुनश्च समाजे कथं ते प्रतिष्ठां स्थापयिष्यन्ति। तदेव अस्माकं शिक्षणस्य मुख्यम् उद्देश्यम् अथवा लक्ष्यं भवति। अस्माकं शिक्षणद्वारा छात्राः कथं प्रभाविताः भविष्यन्ति तदपि कश्चन अस्माकं लक्ष्यं भवति। अर्थात् शिक्षणस्य लक्ष्यद्वयमस्ति। एकं भवति व्यावहारिककौशलप्राप्ति, ते व्यवहारे कथम् उत्तमपरिवर्तनम् आनेष्यन्ति तदपि अस्माकं लक्ष्यमस्ति, पुनश्च समाजे ते कथं प्रभावं स्वस्य प्रतिपादयिष्यन्ति, अस्माकं प्रभावः कथं छात्राणाम् उपरि भविष्यति, एतद्द्वयमेव अस्माकं मुख्यं लक्ष्यं भवति। अग्रे पुनः वयं पश्यामः। इदानीं वयम् उद्देश्यशब्दस्य अर्थं जानीमः। उद्देश्यशब्दस्य अर्थं भवति उत् उपसर्गपूर्वं दिस् धातुः ण्यत् प्रत्यये उद्देश्य इति शब्दः निष्पन्नः भवति। उत् उपसर्गपूर्वं दिस् धातुः कर्मणि ण्यत् प्रयोगे उद्देश्यम् इति शब्दः निष्पन्नः भवति, यस्य अर्थो भवति दिशानिर्देशकरणम् इति। अर्थात् दिगनिर्धारणं, लक्ष्यं निर्धारणम्। उद्देश्यम् अर्थात् लक्ष्यनिर्धारणं। सरलशब्देन वदामि, दिशां दर्शयति। उद्देश्यं किं करोति? दिशां दर्शयति, लक्ष्यं प्रति प्रेरयति च। दिशा मार्गं दर्शयति, किं कार्यम् अस्माकं करणीयं तद् दर्शयति, पुनश्च तदर्थं लक्ष्यं प्रति अपि अस्मान् प्रेरयति। तदेव अस्ति उद्देश्यम्। उद्देश्यविषये अपि अहं विगतदिने अपि उक्तवान्। शिक्षण उद्देश्याय त्रयः मुख्यः बिन्दवः सन्ति। ते भवन्ति दिशां दर्शयति, आवश्यकता परिवर्तनं करोति, अग्रे स क्रियाम् अर्थात् कार्यं करोति। इतोपि उद्देश्यानां सन्दर्भे, शिक्षण उद्देश्यानां सन्दर्भे कश्चन पाश्चात्यवैज्ञानिकः स्वस्य मतं स्थापयति। स भवति बेञ्जमिन् ब्लूम् महोदय। कुत्रचित् अपि शिक्षण उद्देश्यानां सन्दर्भे ब्लूम् महोदयस्य परिभाषा का अस्ति इति प्रश्नम् आगच्छति। बेञ्जमिन् ब्लूम् महोदय वदति, शिक्षण उद्देश्यानां निर्धारणसमये अस्माकं त्रयः पक्षाः निश्चितरूपेण ध्यानं दातव्यं। ते वर्तन्ते ज्ञानात्मकपक्षः, भावात्मकपक्षः, पुनश्च मनोगत्यात्मकपक्षः। एषु त्रिषु विभागेषु अस्माकम् अत्र ध्यानं दातव्यम्। अर्थात् इदानीं जानीमः वयं ज्ञानात्मकपक्षे इत्युक्ते किं, भावात्मकपक्षे इत्युक्ते किं, मनोगत्यात्मकपक्षे इत्युक्ते किम्। एते त्रयः पक्षाः के, एतस्मिन् विषये इदानीं वयं चर्चां कुर्मः। ज्ञानात्मकपक्षः अर्थात् कदाचित् प्रश्नः आङ्ग्लभाषया भवति अथवा
सैकोलजि विषये यदि आगच्छति प्रश्नः तत्र एवं कदाचित् आगच्छति यथा ज्ञानात्मकपक्षः भावात्मकपक्षः मनोगत्यात्मकपक्षः इति प्रश्नः तत्र न भवति। तत्र प्रश्नः भवति कन्जेटिव् डोमिन् पुनश्च एफेक्टिव् डोमिन् पुनश्च सैकोमोटर् डोमिन् एवं प्रकारेण प्रश्नं भवितुम् अर्हति। तत्र एवमपि प्रश्नः भवति उद्देश्यानां सन्दर्भे कः स्वस्य मतम् उपस्थापितवान्, तदा वयं लिखितुम् अर्हामः ब्लूम् महोदय। पूर्णनाम अस्ति बेञ्जमिन् ब्लूम् इति। अग्रे पश्यामः। जानीमः इदानीं ज्ञानात्मकपक्षे इत्युक्ते किम्, अत्र कति सोपानानि सन्ति एतस्मिन् विषये। ज्ञानात्मकपक्षविषये ब्लूम् महोदय वदति, स्वस्य पुस्तके अपि सः लिखितवान्। ज्ञानात्मकपक्षस्य यदा वयम् उद्देश्यानां वर्गीकरणं कुर्मः तदा वयं जानीमः तत्र 6 सोपानानि सन्ति, यथा ज्ञानं, बोधः, प्रयोगः, विश्लेषणं, संश्लेषणं, मूल्याङ्कनम् इति। एते पक्षाणां विषये एव सामान्यरूपेण अहम् अत्र उपस्थापयामि। पश्यामः एकं ग्राफ् चित्रं। ज्ञानं पश्यन्तु, अन्तिमं सोपानं भवति ज्ञानं, पुनश्च सर्वोच्चसोपानं भवति मूल्याङ्कनम्। अतः प्रारम्भिकसमये छात्राः ज्ञानं प्राप्नुवन्ति, मूल्याङ्कनम् अन्तिमसोपाने कुर्वन्ति। प्रश्नः एवमपि भवितुम् अर्हति, ज्ञानात्मकपक्षस्य सर्वन्यूनसोपानं किम् अस्ति, तत्र लेखितुं वयम् अर्हामः। ज्ञानात्मकपक्षस्य सर्वन्यूनतमसोपानं भवति ज्ञानम्, उच्चतरसोपानम् अस्ति मूल्याङ्कनम् इति। अत्र प्रारम्भिकसमये अस्ति ज्ञानम् इति। ज्ञानम् अर्थात् पदानां ज्ञानं भवतु, विशिष्टतथ्यानां ज्ञानं भवतु, किमपि एकस्य विषयस्य ज्ञानं भवतु। अहं पदानां विषये एकम् उदाहरणम् अत्र स्थापयामि। उपरि इति एकं शब्दं बालः शृणोति। शृणोति अर्थात् बालस्य ज्ञानं भवति। अग्रे सः उपरि इति शब्दस्य बोधः द्वितीयं सोपानं, प्रथमे सोपाने सः जानाति एव, ज्ञाने सः उपरि इति शब्दं ज्ञानं तस्य भवति। द्वितीयसोपानमस्ति बोधः। बोधसोपाने किं करोति, तस्य अर्थं सः जानाति। उपरि अर्थात् उपरि भागे इति तस्य बोधः भवति। बोधः अर्थात् सः विषयम् अवगच्छति। तृतीयसोपाने प्रयोगं करोति। उपरि इति शब्दस्य प्रयोगं करोति। कुत्र प्रयोगं करोति, वाक्येषु प्रयोगं करोति। सः प्रयोगं कृत्वा पश्यति वृक्षस्य उपरि वानरः अस्ति। कदाचित् अशुद्धतामपि करोति, वृक्षम् उपरि वानरः अस्ति, वाक्ये प्रयोगं करोति। शुद्धता अशुद्धता विषये तस्य ज्ञानं न भवति, अतः प्रयोगं सः वाक्ये करोति। अग्रे अस्ति विश्लेषणं। चतुर्थसोपाने विश्लेषणं। विश्लेषणम् अर्थात् सः तत्र पश्यति अन्ये जनाः कथं वदन्ति। अन्ये जनाः कथं वदन्ति, अहं वृक्षम् उपरि इति वदामि अथवा वृक्षः उपरि इति अहं वदामि। अन्ये जनाः कथं वदन्ति, अन्ये जनाः वृक्षस्य उपरि वानरः अस्ति अथवा गृहस्य उपरि वानरः अस्ति एवं वदन्ति। अतः सः उपरि इति शब्दस्य स्थाने अथवा अव्ययपदस्य योगे सर्वदा षष्ठीविभक्ति भवति। अतः वृक्षस्य, गृहस्य, मन्दिरस्य उपरि इति मम वक्तव्यम् इति सः चिन्तयति। अर्थात् विश्लेषणं करोति। विश्लेषणम् अर्थात् अन्यजनाः कथं वदन्ति, अहं कथं वदामि, उभयोः मध्ये सः विश्लेषणं करोति। अग्रे अस्ति विश्लेषणात् परं विश्लेषणम् इति शब्दस्य अर्थम् अनालिसिस् करोति। अन्यजनाः कथं वदन्ति, अहं कथं वदामि, उभयोः मध्ये कः प्रभेदः, एतस्मिन् विषये सः एनालिसिस् करोति। संश्लेषणं पञ्चमं सोपानम् अस्ति। संश्लेषणं पश्यति ज्येष्ठजनाः कथं वदन्ति। अर्थात् अहं वदामि सम्यक् अस्ति, अहं येषाम् अनुकरणं करोमि, अहं यैः सह अनालिसिस् करोमि, ते ये कथं वदन्ति सः अपि कश्चन अन्य अंशः अस्ति। ज्येष्ठजनाः कथं वदन्ति, तेषां भाषणे कियत् शुद्धता अस्ति, मम भाषणे कियत् शुद्धता अस्ति, एतद् भवति संश्लेषणम्। अन्ते अस्ति मूल्याङ्कनं। मूल्याङ्कनं सः स्वयं कृत्वा पश्यति कथं जनानां भाषणम् अस्ति। उपरि इति शब्दस्य प्रयोगं कृत्वा अहम् इतोपि किं किं वदिष्यामि, एतत् भवति स्वस्य सः मूल्याङ्कनं करोति। अतः एतदासीत् एव ज्ञानात्मकपक्षस्य 6 पक्षाः। चिन्तय भवन्तः अवगतवन्तः। तथापि इतोपि सरलतया इतोपि सूक्ष्मरूपेण अत्र उक्त्वा अग्रे गच्छामि। ज्ञानात्मकपक्षे 6 पक्षाः सन्ति। तत्र प्रथमं सोपानं भवति ज्ञानं। ज्ञाने विषयज्ञानं, पदानां ज्ञानं भवति। बोधे विषयम् अवगच्छति। प्रयोगे वाक्ये अथवा जीवने तस्य प्रयोगं करोति। विश्लेषणे अनालिसिस् करोति,
तस्मिन् विषये इतोपि सः ज्ञातुम् इच्छति, अन्यजनैः सह स्वस्य विषयं अनालिसिस् करोति, विश्लेषणं करोति। संश्लेषणे ज्येष्ठजनैः सह पुस्तकैः सह एव स्वस्य विषयस्य अथवा पदस्य संश्लेषणं करोति। अन्ते स पूर्वं कथं वदन् आसीत्, इदानीं कथं वदति, उभयोः मध्ये मूल्याङ्कनं करोति। एतदेव ज्ञानात्मकपक्षे अर्थात् विषयस्य ज्ञान एकस्य बालकस्य कथं भवति, एतदेव अत्र मुख्यं लक्ष्यम् आसीत्। अग्रिमं सोपानं प्रति गच्छामः। भावात्मकपक्षः। अग्रिमः सोपानः अस्ति भावात्मकपक्षः। भावात्मकपक्षस्य प्रारम्भिकसमये अर्थं किम् अस्ति सामान्यरूपेण अत्र अहं वदामि। यथा ज्ञानात्मकपक्षस्य मुख्यं लक्ष्यम् आसीत् ज्ञानग्रहणम् इति, तथैव भावात्मकपक्षस्य मुख्यं लक्ष्यमस्ति छात्राणां भावनायां परिवर्तनम्। अर्थात् छात्राः ये बालाः सन्ति तेषां भावने चिन्तने कथं शिक्षकः परिवर्तनं करिष्यति, तेषां भावना कथं परिवर्तनं भविष्यति, तदेव अत्र मुख्यं लक्ष्यम् अस्ति। भावना अर्थात् मनोभाव किमस्ति। भावात्मकपक्षे अभिवृत्ति, मूल्य, रुचि, प्रशंसा, संबंध, उद्देश्यानि इत्यादि सर्वाणि सम्मिलितानि सन्ति। क्षम्यताम्, अभिवृत्ति, मूल्य, रुचि, प्रशंसा एते सर्वे एव अत्र सम्मिलितानि सन्ति। अतः शिक्षकस्य अत्र कर्तव्यं भवति यत् शिक्षकः भावात्मक उद्देश्येन छात्राणां भावात्मकपक्षस्य अर्थात् रुचीनां, संवेगानां, मनोवृत्तीनां, स्थायीभावनां च अधिकाधिकं विकासं कुर्यात्। कथम् इदानीं शिक्षकः अर्थात् अत्र अभिवृत्ति अर्थात् छात्राणां यद् चिन्तनम् अस्ति, मनोभावः कथम् अस्ति, रुचि कस्मिन् क्षेत्रे रुचिः अस्ति, वयं किं कुर्मः चेत् छात्राः इतोपि तद् कर्तुम् अर्हन्ति इत्यादि सर्वेषु विषयेषु सः शिक्षकः चिन्तयति, अनन्तरं सः कार्यं करोति। कथम् एतेषु क्षेत्रेषु छात्राणां विकासः भविष्यति एतस्मिन् विषये अधिकाधिकं सः चिन्तयति। अत्र अधोभागे केचन वर्गाः लिखिताः सन्ति। यथा ग्रहणं, प्रथमे सोपाने भवति ग्रहणम्, अनुक्रिया, सन्तोषः, अनुमूलनं, चिन्तनं, व्यवस्था। किञ्चित् स्पष्टताम् अत्र करोमि। ग्रहणम् अर्थात् प्रारम्भिकसोपाने बालकः विषयं ग्रहणं करोति, कक्षां प्रति गच्छति, कक्षां प्रति गत्वा तत्र वदति अद्य वयं व्याकरणं पठामः अथवा गणितं पठामः। अतः केचन बालाः गणितं पठितुम् इच्छन्ति, ये गणितं पठितुम् इच्छन्ति ते उत्तमभावं प्रदर्शयन्ति, किन्तु ये गणितं पठितुं न इच्छन्ति ते विषयं सम्यक्तया न ग्रहणं कुर्वन्ति। तद् वाक्यं श्रुत्वा स्वस्य प्रतिक्रियां दर्शयन्ति। केचन उत्तमप्रतिक्रियां दर्शयन्ति, केचन सम्यक् प्रतिक्रियां न दर्शयन्ति। तदेव भवति अनुक्रिया। ये पठितुं न इच्छन्ति ते किञ्चित् स्वस्य मुखं मलिनं कुर्वन्ति, ये पठितुम् इच्छन्ति ते आनन्दम् अनुभवन्ति। पठितुं ये इच्छन्ति तेषां कृते समस्या नास्ति, किन्तु ये पठितुं न इच्छन्ति तेषां कृते शिक्षकः किं करोति, इदानीं तत् पश्यामः। अग्रिमं सोपानः अस्ति सन्तोषः। अग्रिमः सोपानः अस्ति सन्तोषः। सन्तोषसोपाने सः किं करोति, यदा छात्राः विषयं श्रुतवन्तः, विषयश्रवणात् परं ते किं कुर्वन्ति, प्रतिक्रियां दर्शयन्ति। प्रतिक्रियापरं कथं छात्राणां मनसि सः सन्तोषः अर्थात् उत्तमभावनायाः जागरणं करिष्यति, तदर्थं च चिन्तयति। इदानीं सः छात्राणां मनसि उत्तमभावनायाः जागरणार्थं सः एका कथां श्रावयति। व्याकरणं पाठयितुम् इच्छति, अतः सः वदति कथामाध्यमेन व्याकरणं पाठयति, जल्पमाध्यमेन पाठयति अथवा नाटक अभिनयनद्वारा पाठयति, येन छात्राः सन्तोषम् अनुभवन्ति। पुनश्च उचितभावद्वारा भाषणस्य क्षमतायाः, विचारस्य अपि सः वर्धनं करोति। अर्थात् व्याकरणं कष्टं नास्ति इति सः तत्र बोधयति। अग्रे अस्ति अनुमूलनम्। अनुमूलनम् अर्थात् अनुमूलने सह छात्राणां सविधे स्थायीभावं प्रदर्शयति। अर्थात् छात्राणां मनसि इदानीं किं भवति, रुचिं सः उत्पादयति। इदानीं तस्य मुख्यं लक्ष्यं किमस्ति, छात्राः पूर्वं गणितम् अथवा व्याकरणं श्रुत्वा कष्टम् अनुभवन्ति स्म, किन्तु इदानीं कथं ते व्याकरणं पठितुम् इच्छुकाः भविष्यन्ति, तदर्थं सः प्रयत्नं करोति, तेषां मनसि स्थिरभावं प्रदर्शयति। सन्तोष इति सोपाने सः छात्राणां कृते कथाम् उक्तवान्, बहूनि उदाहरणानि सः तत्र स्थापितवान्, येन कारणात् इदानीं छात्राः अनुमूलनेन अर्थात् इदानीं ते सम्यक् चिन्तनं प्रदर्शयन्ति।
अर्थात् पठितुं ते इच्छन्ति, इदानीं ते विषयं ग्रहणं कर्तुम् इच्छन्ति। अग्रिमं सोपानम् अस्ति चिन्तनम्। अग्रे सोपानं किम् अस्ति? चिन्तनं। चिन्तनम् इति सोपाने शिक्षकः किं करोति? विषयस्य महत्त्वं प्रदर्शयति। कथं सः तस्य विषयस्य महत्त्वं दर्शयति, अर्थात् इदानीं किं करणीयं, एतद् यदि भवन्तः व्याकरणं पठन्ति चेत् तेन कः लाभः इत्यादि विषये सः केवलं छात्रान् प्रदर्शयति, मार्गं प्रदर्शयति। तत्रापि सः भाषणमाध्यमेन छात्रान् प्रेरयति इतोपि पठितुं। पुनः अन्तिमं सोपानम् अस्ति व्यवस्था। व्यवस्था इति सोपाने सः किं करोति? छात्राणां समक्षम् एतादृशी परिस्थितिः अपि आगच्छति चेत्, नाम कथं ते स्वस्य समस्यायाः समाधानं करिष्यन्ति, तस्मिन् विषये सः छात्रान् मार्गदर्शयति। एवं प्रकारेण भावात्मकपक्षे षड्पक्षाः सन्ति। एकवारं पुनः अत्र किञ्चित् स्पष्टताम् एव करोमि। ग्रहणे विषयग्रहणं भवति, ग्रहणे विषयग्रहणम्। अनुक्रिया इति सोपाने स्वस्य अनुक्रियां ते प्रदर्शयन्ति। सन्तोष इति सोपाने शिक्षकः छात्रान् उचितकथामाध्यमेन छात्राणां मनसि सन्तोषतां जनयति। अनुमूलनम् अग्रिमं सोपानमस्ति अनुमूलनम्। अनुमूलनम् इति सोपाने छात्राः कथं तत्र विषये स्वस्य स्थायीभावं प्रदर्शयिष्यन्ति, कथम् अग्रिमदिवसे छात्राः तथैव व्याकरणम् इति शब्दं श्रुत्वा विरक्तिभावं न प्रदर्शयिष्यन्ति, एतेषु विषयेषु सः प्रयासं करोति। चिन्तनम् इति सोपाने चिन्तनं सोपाने विषयस्य महत्त्वं बोधयति। व्यवस्था सोपाने कथं ते अग्रे अपि तथैव कार्याणि करिष्यन्ति, तदर्थं सः व्यवस्थां करोति। सामान्यरूपेण भवन्तः एतेषु षड् वर्गाणां विषये, पक्षाणां विषये स्मरणे स्थापयन्तु। अग्रिमं सोपानम् अस्ति, अग्रिमं बिन्दुः अस्ति अस्माकं मनोगत्यात्मकपक्षः। मनोगत्यात्मकपक्षे ब्लूम् महोदयस्य अपि षड् पक्षाः सन्ति। ते भवन्ति उद्दीपना, कार्यकरणं, पुनश्च अस्ति नियन्त्रणं, समयोजनं, स्वाभाविकरणं, स्वभावः इति। तथापि केचन ब्लूम् महोदयस्य अत्र मतं न स्वीकुर्वन्ति। तेषां मतानुगुणं कश्चन इतोपि पाश्चात्यवैज्ञानिकः अस्ति स्पिन्सन्, क्ल्यूग्, एतयोः एव पञ्चभागाः सन्ति, तेषाम् एव सोपानानि स्वीकुर्वन्ति। यथा प्रत्यक्षीकरणं, व्यवस्था, निर्देशात्मक अनुक्रिया, कार्यप्रणाली, जटिलप्रत्यक्ष अनुक्रिया। प्रत्यक्षीकरणम् इति शब्दस्य अर्थं किम् इदानीं जानीमः। मनोगत्यात्मकपक्षे पञ्चभागाः सन्ति। न्यूनतरपक्षं प्रत्यक्षीकरणं, अन्तिमं सोपानं भवति जटिल अनुक्रिया। प्रत्यक्षीकरणे विषयम् उपस्थापयति, अग्रे किं करोति? व्यवस्थां करोति। कथं सः तद्विषयं ज्ञातुम् अर्हति, तदर्थं सः व्यवस्थां करोति। निर्देशात्मक अनुक्रिया, यथा निर्देशः अस्ति तथैव कार्यं भवति न वा तद् पश्यति। कार्यप्रणालीसोपाने सः कार्यस्मिन् विषये एव सूचयति। अनन्तरं जटिलप्रत्यक्ष अनुक्रियां कर्तुं सः छात्रान् प्रेरयति। एवं प्रकारेण मनोगत्यात्मकपक्षे ये पञ्चपक्षाः सन्ति तेषां विषये उक्तवान्। सामान्यरूपेण अस्माकं पञ्चपक्षाणां विषये एव स्मरणे स्थातव्यं। यथा प्रत्यक्षीकरणं, व्यवस्था, निर्देशात्मक अनुक्रिया, कार्यप्रणाली, जटिलप्रत्यक्ष अनुक्रिया। एतदेव आसीत् अस्माकं शिक्षणस्य उद्देश्यानां विषये। तथापि एकवारं पुनः अत्र किञ्चित् स्पष्टतां करोमि। ज्ञानात्मकपक्षे षड्पक्षाः सन्ति, तथैव भावात्मकपक्षे षड्पक्षाः, मनोगत्यात्मकपक्षे पञ्चपक्षाः सन्ति। इदानीं वयं भाषाशिक्षणस्य कौशलानां विषये सामान्यरूपेण चर्चां कृत्वा एव अद्यतनकक्षां समापयामः। भाषाशिक्षणाय 4 कौशलानि सन्ति। ते भवन्ति श्रवणं, पुनश्च अस्ति श्रवणं, भाषणं द्वितीयसोपानं, पठनं तृतीयसोपानं, लेखनम् अन्तिमं सोपानम् अथवा चतुर्थं सोपानं। प्रत्येकस्य सोपाने कति उपसोपानानि सन्ति, प्रत्येकस्य सोपानस्य कः गुणः अस्ति, के च दोषाः सन्ति इत्यादि प्रत्येकेषु विषयेषु वयम् अग्रिमदिवसे पठामः। तावत्पर्यन्तं विरमामि। तदा पुनः मिलामः अग्रिमदिवसे। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः। पुनः सायंकाले मिलामः।